मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलम् अञ्जनानन्दनं वीरं जानकीशोकनाशनं कपीशमक्षहन्तारम् वन्दे लङ्काभयङ्करम्। नमोऽस्तु रामाय स लक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः श्रीगुरुभ्यो नमः। नमस्ते। सुन्दरकाण्डं चाप्टर् 50 अथ श्रीमद्वाल्मीकिरामायणे सुन्दरकाण्डे 50 सर्गः। प्रहस्तप्रश्नः। तमुद्वीक्ष्य महाबाहो पिङ्गाक्षं पुरतस्थितं रोषेण महताविष्टो रावणो लोकरावणः शङ्काहतात्मा दध्यौ स कपीन्द्रं तेजसावृतम् किमेप भगवान् नन्दी भवेत् साक्षादिहागतः येन शप्तोऽस्मि कैलासे मया सञ्चालिते पुरा सोऽयं वानरमूर्तिः स्यात् किं स्विद्बाणोऽपि वासुरः स राजा रोषतामाक्षः प्रहस्तं मन्त्रिसत्तमम् कालयुक्तम् उवाचेदं वचो विपुलमर्थवत् दुरात्मा पृच्छ्यतामेष कुतः किं वास्य कारणम् वनभङ्गे च कोऽस्यार्थो राक्षसीनां च तर्जने मत्पुरीमप्रधृष्यां वा गमने किं प्रयोजनम् आयोधने वा किं कार्यम् पृच्छ्यतामेष दुर्मतिः रावणस्य वचः श्रुत्वा प्रहस्तो वाक्यमब्रवीत् समाश्वसिहि भद्रन्ते नभिः कार्या त्वया कपे यदि तावत् त्वमिन्द्रेण प्रेषितो रावणालयम् तत्त्वमाख्याहि मा भूते भयं वानरमोक्ष्यसे यदि वै श्रवणस्य त्वं यमस्य वरुणस्य वा चाररूपमिदं कृत्वा प्रविष्टो नः पुरीमिमाम् विष्णुना प्रेषितो वापि दूतो विजयकाङ्क्षिणा न हि ते वानरं तेजो रूपमात्रं तु वानरं तत्त्वतः कथयस्वाद्य ततो वानरमोक्ष्यसे अनृतं वदतश्चापि दुर्लभं तव जीवितम् अथवा यन्निमित्तं ते प्रवेशो रावणालये एवमुक्तो हरिवरस्तदा रक्षो गणेश्वरम् अब्रवीन्नास्मि शक्रस्य यमस्य वरुणस्य वा धनदेन न मे सख्यं विष्णुना नास्ति चोदितः जातिरेव मम त्वेषा वानरोऽहम् इहागतः दर्शने राक्षसेन्द्रस्य दुर्लभे तदिदं मया वनं राक्षसराजस्य दर्शनार्थे विनाशितं ततस्ते राक्षसाः प्राप्ता बलिनो युद्धकाङ्क्षिणः
रक्षणार्थं तु देहस्य प्रतियुद्धामया रणे अस्त्रपाशैर्न शक्योऽहं बद्धुं देवासुरैरपि पितामहादेववरो ममाप्येषोऽभ्युपागतः राजानं द्रष्टुकामेन मयास्त्रम् अनुवर्तितम् विमुक्तो ह्यहमस्त्रेण राक्षसैस्त्वभिपीडितः केनचिद्राजकार्येण सम्प्राप्तोऽस्मि तवान्तिकम् दूतोऽहम् इति विज्ञेयो राघवस्यामितौजसः श्रूयताञ्चापि वचनम् मम पथ्यम् इदं प्रभो। इत्यार्षे श्रीमद् रामायणे सुन्दरकाण्डे 50 सर्गः।